नमस्ते प्रिय प्रेक्षकाः। अत्र कल्याणवर्मणा विरचितात् सारावली नाम ज्योतिषग्रन्थात् ग्रहाणां योगप्रकरणमेव वयं चर्चां कुर्मः। अत्र ग्रहाणां योगप्रकरणे षड्ग्रहयोगनिरूपणमेव अहमत्र करोमि। प्रथमतः भवन्तः श्लोकमिमं पठन्तु। तीर्थेषु सदा रमते पुत्रैर्नित्यं धनेन रहितैश्च वनपर्वतोपवासी बुधाररविजीव शनि शुक्रैः। अतः श्लोकस्य सारांशस्य अहं विशदीकरोमि। योगेऽस्मिन् जातः नरः कीदृशः भवति? अस्मिन् योगे च त्रयः शुभग्रहाः त्रयः पापग्रहाश्च आगच्छन्ति। अत्र पापग्रहेषु आदित्यः कुजः शनिश्च, शुभग्रहेषु बुधः गुरुः शुक्रश्च। येषां त्रयाणां शुभग्रहाणां त्रयाणां पापग्रहाणाम् आहत्य षड्ग्रहाणां योगे जातः नरः कीदृशः भवति इति आचार्यः विशदीकरोति। अत्र योगेऽस्मिन् जातः नरः तीर्थेषु सदा रमते। अस्य तीर्थाटनविषये रतिः भवति इत्यर्थः। अत्र गङ्गादिपुण्यतीर्थसङ्केतेषु स्नानादिकर्मनिरतः भवत्ययम् इत्यर्थः। पुनः सः वनपर्वतोपवासी भवति। वने पर्वतदेशेषु वनप्रदेशेषु पर्वतप्रदेशेषु च सः वसति। वनप्रदेशे पर्वतप्रदेशे च उपवेशि इत्यर्थः। उपवस्तुं शीलम् अस्य अस्ति इति उपवेशि। अतः सः वनप्रदेशे पर्वतदेशे च वसन्नेव वर्तते। अतः एव अस्य नित्यं पुत्रैः धनैश्च रहितस्य भवति अयं जनः। सः पुत्रैः स्वसन्तानैः धनैः च सदा रहितः भवति इत्यर्थः। अतः सः स्वपुत्रैः धनैश्च रहितः भवति इति अस्य श्लोकस्य वाक्यस्य सारांशः भवति। धन्यवादः।